च मे ग्राम्याश्च मे वसवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वृत्तिश्च मे भोजिश्च मे वसुध मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एवश्च मे इदिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगोंश्च मे ओम शान्तिः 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 शम्भवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवहुतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां तदे नमः या दैशुश्रोतमा शिवं बभूवते नमः शिवाशरव्याय नवददानो रुद्रमृडया या ते रुद्रशिवा तनोरघोरापापकाशिनी तया नस्तनुवासन्दमया गिरिशन्ताभिजागशीः आर्जङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरुमाहिगोंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोदधिपतिपदा देव्योऽभिषक् अयेकश्च सर्वाञ्जम्भयन् सर्वाश्चयातु धान्यः असौयस्ताम्रो रणोदभ्रस्व मङ्गलः ये चेमामं रुद्राभितो दिक्षु श्रदाः सहस्रशो वैशाखो हेणैमहे असव्यो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वारोहन्तेभ्यो करन्नमः प्रपञ्चधन्वरस्मुभयोगात्मयोज्याम् याश्च देहस्तैषवपगादा भगवो वप अवदत्यधनस्वगं सहस्राक्षसुते शुधे नम आशवेदाजिराय नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वस्मान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवच नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टमे च प्रविशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिपते च नमस्तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किंकौशलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो कृतय्याय च वेश्प्याय च नमः पाकौंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपकुरमाणाय च भिक्षते उमापते शंभो शंकर पशुपते नंदिवाहन नागभूषण चंद्रशेखर कलाधर नंदिवाहन नागभूषण चंद्रशेखर
वाक्यमौलिस्फुर तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्या मणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणां तरङ्गिताक्षीं द्रुतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृता मयूकै अहमित्येव विभावयें भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाम्बां पीतवस्त्रां करकलितलसद्देवपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपना मणिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सचरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषोज्ज्वलां जपाकुसुमभासुरां जपविदो स्मरेदम्बिकाम् ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुच्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकारां सुसोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरा मज्जद्ब्रह्माण्डमण्डला रौद्रिणि भद्रकाळि भगला रौद्रिणि भद्रकाळि भगला रौद्रिणि भद्रकाळि भगला ज्वालामुखी वैष्णवी रौद्रिणि भद्रकाळि भगला ज्वालामुखी वैष्णवी ब्रह्माणि त्रिपुरान्तकी सुरनुता हे दीप्यमानोज्ज्वला ब्रह्माणि त्रिपुरान्तकी सुरनुता हे दीप्यमानोज्ज्वला पशूलधनुकुशङ्कुशधरी पशूलधनुकुशङ्कुशधरी अर्धेन्दुबिम्बाधरी पशूलधनुकुशङ्कुशधरी अर्धेन्दुबिम्बाधरी वराही मधुकैटभ प्रसवणी वाणी रमा सेविता वराही मधुकैटभ प्रसवणी वाणी रमा सेविता मल्लादासुरमूर्खदैत्यदमनी माहेश्वरी अंबिका चित्रोऽपि परदेवता भगवती मल्लादासुरमूर्खदैत्यदमनी माहेश्वरी अंबिका चित्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी चित्रोऽपि परदेवता अम्बा पालित भक्तराजरनिसम् अम्बाष्टकं यः पठेत् गम्बालोककटाक्षवीक्षललिता ऐश्वर्यसमृद्धिता अम्बा पावन मन्त्रराजपठना दन्ते स मोक्षप्रदा छिद्रोऽपि परदेवता भगवती